अथ 67तमः सर्गः। तम् दृष्ट्वा जृम्भमाणम् ते क्रमितुम् शतयोजनम् वेगेनापूर्यमाणम् च सहसा वानरोत्तमम् सहसा शोकमुत्सृज्य प्रहर्षेण समन्विताः विनेदुस्तुष्टुवुश्चापि हनूमन्तम् महाबलम् प्रहृष्टा विस्मिताश्चापि ते वीक्षन्ते समम् ततः त्रिविक्रमम् कृतोत्साहम् नारायणमिव प्रजाः संस्तूयमानो हनुमान् व्यवर्धत महाबलः समाविध्य चलाङ्गूलम् हर्षाद्बलमुपेयिवान् तस्य संस्तूयमानस्य वृद्धैर्वानरपुङ्गवैः तेजसा पूर्यमाणस्य रूपमासीदनुत्तमम् यथा विजृम्भते सिंहो विवृते गिरिगह्वरे मारुतस्यौरसः पुत्रस्तथा सम्प्रति जृम्भते अशोभतमुखम् तस्य जृम्भमाणस्य धीमतः अम्बरीशोपमम् दीप्तम् विधूम इव पावकः हरीणामुत्थितो मध्यात् सम्प्रहृष्टतनूरुहः अभिवाद्य हरीन् वृद्धान् हनूमानिदमब्रवीत् आरुजन् पर्वताग्राणि हुताशनसखोऽनिलः बलवानप्रमेयश्च वायुराकाशगोचरः तस्याहम् शीघ्रवेगस्य शीघ्रगस्य महात्मनः मारुतस्यौरसः पुत्रः प्लवनेनास्मि तत्समः उत्सहेयम् हि विस्तीर्णमालिखन्तमिवाम्बरम् मेरुम् गिरिमसङ्गेन परिगन्तुम् सहस्रशः बाहुवेगप्रणुन्नेन सागरेणाहमुत्सहे समाप्लावयितुम् लोकम् सपर्वतनदीह्रदम् ममोरुजङ्घावेगेन भविष्यति समुत्थितः समुत्थितमहाग्राहः समुद्रो वरुणालयः पन्नगाशनमाकाशे पतन्तम् पक्षिसेवितम् वैनतेयमहम् शक्तः परिगन्तुम् सहस्रशः उदयात् प्रस्थितम् वापि ज्वलन्तम् रश्मिमालिनम् अनस्तमितमादित्यमहम् गन्तुम् समुत्सहे ततो भूमिमसंस्पृष्ट्वा पुनरागन्तुमुत्सहे प्रवेगेनैव महता भीमेन प्लवगर्षभाः उत्सहेयमतिक्रान्तुम् सर्वानाकाशगोचरान् सागरान् छोषयिष्यामि दारयिष्यामि मेदिनीम् पर्वतांश्चूर्णयिष्यामि प्लवमानः प्लवङ्गमः हरिष्याम्युरुवेगेन प्लवमानो महार्णवम् लतानाम् विविधम् पुष्पम् पादपानाम् च सर्वशः अनुयास्यति मामद्य प्लवमानम् विहाय सा भविष्यति हि मे पन्था स्वातेः पन्था इवाम्बरे चरन्तम् घोरमाकाशमुत्पतिष्यन्तमेव च द्रक्ष्यन्ति निपतन्तम् च सर्वभूतानि वानराः महामेरुप्रतीकाशम् माम् द्रक्ष्यध्वम् प्लवङ्गमाः दिवमावृत्य गच्छन्तम् ग्रसमानमिवाम्बरम् व्यधमिष्यामि जीमूतान् कम्पयिष्यामि पर्वतान् सागरम् शोषयिष्यामि प्लवमानः समाहितः वैनतेयस्य वा शक्तिर्मम वा मारुतस्य वा ऋते सुपर्णराजानम् मारुतम् वा महाबलम् न तद्भूतम् प्रपश्यामि यन्माम् कृतमनुव्रजेत् निमेषान्तरमात्रेण निरालम्बनमम्बरम् सहसा निपतिष्यामि घनाद्विद्युदिवोत्थिता भविष्यति हि मे रूपम् प्लवमानस्य सागरम् विष्णोः प्रक्रममाणस्य तदा त्रीन् विक्रमानि वा बुद्ध्या चाहम् प्रपश्यामि मनश्चेष्टा च मे तथा अहम् द्रक्ष्यामि वैदेहीम् प्रमोदध्वम् प्लवङ्गमाः मारुतस्य समो वेगे गरुडस्य समो जवे अयुतम् योजनानाम् तु गमिष्यामीति मे मतिः वासवस्य स वज्रस्य ब्रह्मणो वा स्वयम्भुवः विक्रम्य सहसा हस्तादमृतम् तदिहानये लङ्काम् वापि समुत्क्षिप्य गच्छेयमिति मे मतिः तमेवम् वानरश्रेष्ठम् गर्जन्तममितप्रभम् प्रहृष्टा हरयस्तत्र समुदैक्षन्त विस्मिताः तच्चास्य वचनम् श्रुत्वा ज्ञातीनाम् शोकनाशनम् उवाच परिसम्भृष्टो जाम्बवान् प्लवगेश्वरः
वीरकेसरिणः पुत्रवेगवन्मारुतात्मजा ज्ञातीनाम् विपुलः शोकस्त्वया तात प्रणाशितः तव कल्याणरुचयः कपिमुख्याः समागताः मङ्गलान्यर्थसिद्ध्यर्थम् करिष्यन्ति समाहिताः ऋषीणाम् च प्रसादेन कपिवृद्धमतेन च गुरूणाम् च प्रसादेन सम्प्लवत्वम् महार्णवम् स्थास्यामश्चैकपादेन यावदागमनम् तव त्वद्गतानि च सर्वेषाम् जीवनानि वनौकसाम् ततश्च हरिशार्दूलस्तानुवाच वनौकसः कोऽपि लोकेन मे वेगम् प्लवने धारयिष्यति एतानीह नगस्यास्य शिलासङ्कटशालिनः शिखराणि महेन्द्रस्य स्थिराणि च महान्ति च येषु वेगम् गमिष्यामि महेन्द्रशिखरेष्वहम् नानाद्रुमविकीर्णेषु धातुनिष्पन्दशोभिषु एतानि मम वेगम् हि शिखराणि महान्ति च प्लवतो धारयिष्यन्ति योजनानामितः शतम् ततस्तु मारुतप्रख्यः स हरिर्मारुतात्मजः आरुरोहनगः श्रेष्ठम् महेन्द्रमरिमर्दनः वृतम् नानाविधैः पुष्पैर्मृगसेवितशाद्वलम् लताकुसुमसम्बाधम् नित्यपुष्पफलद्रुमम् सिंहशार्दूलसहितम् मत्तमातङ्गसेवितम् मत्तद्विजगणोद्घुष्टम् सलिलोत्पीडसङ्कुलम् महद्भिरुच्छ्रितम् शृङ्गैर्महेन्द्रम् स महाबलः विचचार हरिश्रेष्ठो महेन्द्रसमविक्रमः पादाभ्याम् पीडितस्तेन महाशैलो महात्मना रराससिंहाभिहतो महान्मत्त इव द्विपः मुमोच सलिलोत्पीडान् विप्रकीर्णशिलोच्चयः वित्रस्तमृगमातङ्गः प्रकम्पितमहाद्रुमः नानागन्धर्वमिथुनैः पानसंसर्गकर्कशैः उत्पतद्भिर्विहङ्गैश्च विद्याधरगणैरपि त्यज्यमानमहासानुः सन्निलीनमहोरगः शैलशृङ्गशिलोत्पातस्तदा भूत्स महागिरिः निःश्वसद्भ्यस्तदातैस्तु भुजगैरर्धनिःसृतैः सपताक इवाभाति सतदा धरणीधरः ऋषिभिस्त्राससम्भ्रान्तैस्त्यज्यमानः शिलोच्चयः सीदन्महति कान्तारे सार्थहीन इवाध्वगः स वेगवान् वेगसमाहितात्मा हरिप्रवीरः परवीरहन्ता मनः समाधाय महानुभावो जगामलङ्काम् मनसा मनस्वी इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 67तमः सर्गः किष्किन्धाकाण्डम् सम्पूर्णम्।